Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, Shlokas 67 and 68. Indriyanam hi charatam yanmanonu vidhiyate tadasya harati prajñam vayurnavamivambhasi tasmadyasya mahabaho nigrihitani sarvashaha इंद्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। इंद्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। हरिः ओम्।